एकषष्टितमः सर्गः। सूर्यानुगमनाख्यानम्। ततस्तद्दारुणं कर्म दुष्करं साहसात् कृतम् आचचक्षे मुनेः सर्वं सूर्यानुगमनं तदा भगवन् प्रणयुक्ता त्वल्लज्जया व्याकुलेन्द्रियः परिश्रान्तो न शक्नोमि वचनं प्रतिभाषितुम् अहं चैव जटायुश्च सङ्घर्षाद्दर्पमोहितो आकाशं पतितो वीरौ जिज्ञासन्तो पराक्रमं कैलासशिखरे बद्ध्वा मुनीनामग्रतः पणं रविस्यादानो यातव्यो यावदस्तं महागिरिम् अथवां युगपत्प्राप्ता वपश्याव महीतले रथचक्रप्रमाणानि नगराणि पृथक् पृथक् क्वचिद्वादित्रघोषांश्च ब्रह्मघोषांश्च शुश्रुवः गायन्तीश्चाङ्गना बह्वीः पश्यावो रक्तवाससः तूर्णमुत्पत्य चाकाशमादित्यपथमाश्रितौ आवामालोकयावत् तद्वनं शाद्वलसंस्थितम् उपलैरिव सञ्छन्ना दृश्यते भूशिलोच्छयैः अपगाभिश्च संवीता सूत्रैरिव वसुन्धरा हिमवांश्चैव विन्ध्यश्च मेरुश्च सुमहान्नगः भूतले सम्प्रकाशन्ते नागा इव जलाशये तीव्रः स्वेदश्च खेदश्च भयं चासीत्तदावयोः समाविशतिमोहश्च शममूर्च्छा च दारुणा न दिग्विज्ञायते याम्यानाग्नेयेन च वारुणी युगान्ते नियतो लोको हतो दग्ध इवाग्निना मनश्च मे हतं भूयः सन्निवर्त्यतो संशयं यत्नेन महता ह्यस्मिन् पुनः सन्धाय चक्षुषी यत्नेन महता भूयो रविः समवलोकितः तुल्यः पृथ्वी प्रमाणेन भास्करः प्रतिभातिनो जटायुर्मामनापृच्छ्य निपपातमहीततः तं दृष्ट्वा तूर्णमाकाशादात्मनं मुक्तवाहनं पक्षाभ्यां च मया गुप्तो जटायुर्न प्रदह्यते प्रमादात् तत्तन्निर्दग्धः पतन् वायुपथादहम् आशङ्के तन्निपतितं जनस्थाने जटायुषम् अहं तु पतितो विन्ध्ये दग्धपक्षो जडीकृतः राज्येन हीनो भ्रात्रा च पक्षाभ्यां विक्रमेण च सर्वथा मर्तुमेवेच्छन् पतिष्ये शिखराद्गिरेः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सूर्यानुगमनाख्यानं नाम एकषष्टितमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।